श्रीकृष्णताण्डवस्तोत्रं पठिस्तुन्नवारु बालसुब्रह्मण्यं कलवपल्लि भजेकनन्दनं समस्तपापखण्डनं सुभक्तचित्तरञ्जनं सदैव नन्दनन्दनं सुपिच्छगुच्छमस्तकं सुनातवेणुहस्तकम् अनङ्गरङ्गसारकं नमामि सागरं भजे नमामि सागरं भजे मनोजगर्वमोचनं विशालफाललोचनं विघातकोपशोभनं नमामि पद्मलोचनं करालविन्दभूधरं स्मितावलोकसुन्दरम् महेन्द्रमानदारणं नमामि कृष्णवाणम् नमामि कृष्णवारणम् कदम्बसूनकुण्डलं सुचारुकण्डमण्डलम् व्रजाङ्गनैकवल्लभं नमामि कृष्णदुर्लभम् यशोदया समोदया सकोपया दयानिधिं उलूखले सुदुस् नमामि नन्दनन्दनं नमामि नन्दनन्दनं नवीनगोपसागरं नवीन केलिमन्दिरं नवीनमेघसुन्दरं भजे व्रजैकमन्दिरं सदैव पादपङ्कजं मदीयमानसेनिजम् ददाति नन्दबालक समस्तभक्तपालक समस्तभक्तपालकः समस्त गोपसागरी हृदं प्रजैकमोहनं नमामि कुञ्जमध्यगं प्रसूनं बालशोभनम् धृगन्तकान्तलिङ्गणं सहासबालसङ्गिनं दिने दिने नवं नवं नमामि नन्दसंभवं दिने दिने नवं नवं नमामि नन्दसंभवम् गुणाकरं सुखाकरं कृपाकरं कृपावनं सदा सुखैकदायकं नमामि गोपनायकम् समस्तदोषशोषणं समस्तलोकतोषणं समस्तदा समानसं नमामि कृष्ण बालकं समस्तदा नमामि कृष्ण बालकम् दृगन्तचारु दृगन्तचारुसायकं नमामि वेणुनायकम् भवो भवावतारकं भवाप्तिकर्णतारकम् मते किशोरकम् नमामि दुग्धचोरकम् विमुग्धमुग्धगोपिका मनोजदायकं हरिं नमामि जम्बुकानने प्रवृद्धवह्नि पायनं यथा तथा यथा तथा तथैव था था कृष्ण सर्वदा मया सदैव गीयतां तथा कृपावितीयतां। सदैव गीयतां तथा कृपा इति श्रीकृष्णताण्डवस्तोत्रम्